योऽसौ सर्वेषु वेदेषु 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 पठ्यते ह्यज ईश्वरः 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 योऽसौ सर्वेषु वेदेषु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः पठ्यते ह्यज ईश्वरः योऽसौ सर्वेषु वेदेषु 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 पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा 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 तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु अकायो निर्गुणो ह्यात्मा अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु अकायो निर्गुणो ह्यात्मा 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 तन्मे मनः शिवसङ्कल्पमस्तु
अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु कायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु कायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु अकायो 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 निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टं धनेन गोभिर्जुष्टं धनेन गोभिर्जुष्टं धनेन गोभिर्जुष्टं धनेन गोभिर्जुष्टं धनेन गोभिर्जुष्टं धनेन यायुषा च बलेन च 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 गोभिर्जुष्टं धनेन गोभिर्जुष्टं धनेन यायुषा च बलेन च यायुषा च बलेन च गोभिर्जुष्टं धनेन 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 यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षन् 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 तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु प्रजया पशुभिः पुष्कराक्षन् प्रजया पशुभिः पुष्कराक्षन् तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु प्रजया पशुभिः पुष्कराक्षन् तन्मे मनः शिवसङ्कल्पमस्तु प्रजया
पशुभिः पुष्कराक्षन् तन्मे मनः शिवसङ्कल्पमस्तु प्रजया पशुभिः पुष्कराक्षन् तन्मे मनः शिवसङ्कल्पमस्तु प्रजया पशुभिः पुष्कराक्षन् तन्मे मनः शिवसङ्कल्पमस्तु प्रजया पशुभिः पुष्कराक्षन् तन्मे मनः शिवसङ्कल्पमस्तु प्रजया पशुभिः पुष्कराक्षन् तन्मे मनः शिवसङ्कल्पमस्तु प्रजया पशुभिः पुष्कराक्षन् तन्मे मनः शिवसङ्कल्पमस्तु प्रजया पशुभिः पुष्कराक्षन् तन्मे मनः शिवसङ्कल्पमस्तु प्रजया पशुभिः पुष्कराक्षन् तन्मे प्रजया पशुभिः पुष्कराक्षन् तन्मे मनः शिवसङ्कल्पमस्तु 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 गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षन् तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षन् तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षन् तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् सुगन्धिं पुष्टिवर्धनम् सुगन्धिं पुष्टिवर्धनम् सुगन्धिं पुष्टिवर्धनम् सुगन्धिं पुष्टिवर्धनम् सुगन्धिं पुष्टिवर्धनम् त्र्यम्बकं यजामहे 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 सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् उर्वारुकमिव बन्धनान् उर्वारुकमिव बन्धनान् उर्वारुकमिव बन्धनान् उर्वारुकमिव बन्धनान् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् मृत्योर्मुक्षीयमामृतात् मृत्योर्मुक्षीयमामृतात्
मृत्योर्मुक्षीयमामृतात् मृत्योर्मुक्षीयमामृतात् मृत्योर्मुक्षीयमामृतात् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिव सङ्कल्पमस्तु तन्मे मनः शिव सङ्कल्पमस्तु उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् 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 तन्मे मनः शिव सङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिव सङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिव सङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिव सङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिव सङ्कल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिव सङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिव सङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिव सङ्कल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिव सङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिव सङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते यज ईश्वरः
अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टम् धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षम् तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यत् सम्मितं मनः सञ्चरन्ति तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथेषु धीराः यदपूर्वं यक्षमन्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासो यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु शुशारविरष्टानि वयं मनुष्यान्मे नियुते पशुभिर्वाजिनीवान् प्रविष्टे यदचरय्यविष्टं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचस्तामयजोगुंषि यस्मिन् प्रतिष्ठा रशनाभाविभारा आह यस्मिद्गश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठं दृशतगुं सुवेयै यज्ञस्य गुह्यन्नवनावमाय्यम् दश पञ्च त्रिगुंशते यत्परं तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदयितु सर्वं तत्सुप्तश्च तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेनो विश्वं जगतो बभूव येनेवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमास्तन्मे मनः शिवसङ्कल्पमस्तु येन द्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदयं ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एका च दश च शतं च सहस्रं चायुतं च नियुतं च प्रयुतं चार्बुदं च निर्बुदं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्च पञ्चादश शतकं सहस्रमयुतं निर्बुदं च ते अग्निचित्तेष्टकास्तागुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेदं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्येदं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वावृणुत इन्दुम् स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतो धीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु
या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुः सामाथर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणतः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यत्संवितं मनः सञ्चरन्ति तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विततेषु धीरा यदपूर्वं यक्षमन्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु तुषारतिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान् हृत्प्रविष्टं यदचरं यविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामयजोगुंषि यस्मिन् प्रतिष्ठा रशनाभाविबारा यस्मिज्ञश्चित्तगं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीर्यै यज्ञस्य गुह्यन्नवनावमाय्यम् दश पञ्चत्रिगुंशतं यत्परं तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदयितु सर्वं तत्सुप्तस्य तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेदौ विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमास्तन्मे मनः शिवसङ्कल्पमस्तु ये नद्यो पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगत्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एका च दश च शतं च सहस्रं चायुतं च नियुतं च प्रयुतं चार्बुदं च निर्बुदं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्च पञ्चादश शतगुं सहस्रमयुतं निर्बुदं च ते अग्निचित्तेष्टकास्तागं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्येदं धीराः पुनन्ति कवयो ब्रह्मा
इन्दुम् स्थावरं जङ्गमञ्जौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुः सामाथर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टन् धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यत् संवितं मनः सञ्चरन्ति तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथेषु धीराः यदपूर्वै यक्षमन्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु तुषारधिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान् प्रविष्टं यदचरं यविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामयजोगुंसि यस्मिन् प्रतिष्ठा रशनाभाविभाराः यस्मिज्ञश्चित्तकं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठं त्रिशतकं सुवीर्यं यज्ञस्य गुह्यन्नवनावमायेयम् दश पञ्चत्रिपुंशतं यत्पठन् तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदयितु सर्वं तत्सुप्तस्य तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेनो विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमास्तन्मे मनः शिवसङ्कल्पमस्तु येन द्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगत्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु
एका च दश च शतं च सहस्रं चायुतं च नियुतं च प्रयुतं चार्बुदं च निर्बुदं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्च पञ्चादश शतकं सहस्रमयुतं निर्बुदं च ते अग्निचित्तेष्टकास्तागुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेदं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्येदं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वावृणुत इन्दुम् स्थावरं जङ्गमन्द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतो धीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुः सामाथर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु